मृत्युञ्जातवेदसम् देवम् वहन्ति केतवाः दृशे विश्वाय सूर्यम् अपत्येतायवो यथा नक्षत्रायन्त्यक्तुभिः सूराय विश्वचक्षसे अदृश्रमस्य केतवो विरश्मयोजनाङ्कनो भ्राजन्तो अग्नयो यथा तरणिर्विश्वदर्शतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनम् प्रत्यङ्देवानाम् विशः प्रत्यङ्गुदेशि मानुषान् प्रत्यङ्विश्वम् स्वर्दृशे येनापावकचक्षसा भुरण्यन्तम् जनाङ्कनो त्वम् वरुण पश्यसि विद्या मे शिरजस्पृथ्वः मिमानो अक्तुभिः पश्यञ्जन्मानि सूर्य सप्तत्वा हरितो रथे वहन्ति देवसूर्य शोचिष्के संविचक्षण अयुक्त सप्तशुन्ध्युवः सूरो रथस्य नप्त्याः ताभिर्याति स्वयुक्तिभिः उद्वयन्तमसस्परिज्योतिष्पश्यन्त उत्तरम् देवम् देवत्रा सूर्यमगन्मज्योतिरुत्तमम् उद्यन्नद्यमित्रमः आरोहन्नुत्तरान् दिवम् रुद्रोगम् मम सूर्यहरिमाणम् च नाशय शुकेषु मे हरिमाणम् रोपणाकासु दध्मसि अथो हारिद्रवेषु मे हरिमाणम् निदध्मसि उदगादयमादित्यो विश्वेन सहसा सह विशन्दम् मह्यम् रन्धयन्मो अहन्विषते रथम् ओ